मुनित्रयं नमस्कृत्य इतः पूर्वं पाठितं परनित्य अंतरंगापवादानाम् उत्तरोत्तरं बलीयः। अनन्तरम् अन्या परिभाषा वर्तते असिद्धं बहिरंगमंतरंगे इति। असिद्धं बहिरंगमंतरंगे अहं पूर्वमेव उक्तवान्। अत्र परिभाषा त्रिविधा। परिभाषा वाचनिका परिभाषा, ज्ञापकसिद्धा परिभाषा एवं लोकन्यायसिद्धा परिभाषा। अहं वाचनिकपरिभाषायाः उदाहरणम् उक्तवान्। इको गुणवृद्धि अचश्च इत्यादि सूत्राणि सूत्रकार्येण यानि सूत्राणि उक्तानि तान्येव। ज्ञापकसिद्धाः परिभाषाः नाम प्रत्याहारेषु इतां न ग्रहणम्, अनुनासिक इत्यादि निर्देशात् इत्यादिकम्। एवमेव लोकन्यायसिद्धा परिभाषा इत्यस्य उदाहरणं भवति असिद्धं बहिरंगमंतरंगे इति। इदानीं पश्यन्तु, वयम् अस्माकं गृहे, उदाहरणार्थं वदामि, अस्माकं गृहे वयं तिष्ठामः। तत्र किञ्चित् कार्यं वर्तते गृहे, पूजादिकम् अथवा सन्ध्यावन्दनम् इत्यादि कार्यं वर्तते। तदा कश्चन मम गृहं प्रति आगच्छति इति मन्यते। यदा कश्चन किञ्चित् मित्रम् आगच्छति चेत् तं मित्रम् आहूय उपविश इति वदामः। उपविश इति उक्त्वा अन्तः गत्वा अस्माकं सन्ध्यावन्दनादि कार्यं कृत्वा अनन्तरम् आगत्य तस्य मेलनं कुर्मः। प्रथमतः किं कुर्मः? सन्ध्यावन्दनादि कार्यं कुर्मः। तथा च कुतः इत्युक्ते सन्ध्यावन्दनादि कार्यम् अन्तरङ्गकार्यं, मित्रस्य मेलनं तावत् बहिरङ्गकार्यम्। अतः तस्य प्राधान्यं नास्ति, परन्तु सन्ध्यावन्दनस्य प्राधान्यं वर्तते इति कृत्वा प्रथमं किं कुर्मः? सन्ध्यावन्दनं कुर्मः, अनन्तरं तस्य मेलनं कुर्मः। तथा च अंतरंगं प्रबलं भवति इत्यर्थः। अंतरंगकार्यं सन्ध्यावन्दनादिकं। तथा च लोकसिद्धः खलु अयं न्यायः, लोकसिद्धः वर्तते। यदा तु अस्माकं किञ्चित् मित्रम् आगच्छति, तन्मित्रम् अस्माकं बहु उपकारं कृतवान् चेत् तदा किं कुर्मः वयम्? अस्माकम् आसनम् अपि त्यक्त्वा तम् आहूय उपविश इति उक्त्वा तस्य मेलनं कृत्वा अनन्तरं सन्ध्यावन्दनं कुर्मः। तदा तावत् तन्मित्रस्य मेलनम् एव अन्तरङ्गकार्यं भवति। तथा च अन्तरङ्गकार्यम् अस्माकं मनसि या भावना भवति सा एव किं भवति? अन्तरङ्गकार्यं भवति। एवञ्च लोकन्यायसिद्धः वर्तते। तद्वत् अत्रापि असिद्धं बहिरंगमंतरंगे इति। असिद्धं बहिरंगमंतरंगे अत्र उदाहरणं तावत् पूर्वमेव उक्तवन्तः। पूर्वमेव कुतः इत्युक्ते उभये इत्यत्र यद्यपि प्रथमचरमतयाल्पार्धकतिपयनेमाश्च इति परसूत्रं वर्तते, परन्तु सर्वादीनि सर्वनामानि इति सूत्रं तावत् अंतरंगसूत्रं वर्तते। तथा च अल्पापेक्षम् अंतरंगं। तथा च अंतरंगं यदि भवति तदा परमपि सूत्रं यदि परसूत्रमपि भवति चेत् तद् बहिरंगमेव भवति। अतः असिद्धं बहिरंगम् अंतरंगे, अंतरंगे कर्तव्य, अंतरंगे कार्ये कर्तव्ये बहिरंगसूत्रम् असिद्धं भवति। तन्न दृश्यते इत्यर्थः। तन्न दृश्यते, किन्तु अंतरंगसूत्रस्य कार्यम् एव भवति इत्यर्थः। परसूत्रम् अपि बहिरंगसूत्रं भवति तत्। एवम् अवगतं खलु? अनन्तरं विद्यते अकृतव्यूहाः पाणिनीयाः इति।
अकृतव्यूहाः पाणिनीयाः इयमपि काचन परिभाषा, इयमपि लोकन्यायसिद्धा परिभाषा एव। तत्र अकृतव्यूहाः इत्यस्ति, तत्र विग्रहवाक्यम् एवं भवति, ऊह्यते इति ऊहः, ऊह्यते नाम तर्क्यते इत्यर्थः, तर्क्यते ऊहनम् ऊहा करोति इत्यर्थः। एवञ्च ऊह्यते तर्क्यते इति ऊहः, विशिष्टः ऊहः व्यूहः, विशिष्टः व्यूहः ऊहः, न कृतः अकृतः, न कृतः अकृतः, अकृतः व्यूहः यैः ते अकृतव्यूहाः इति विग्रहवाक्यम्। अर्थात अकृतव्यूहाः के पाणिनीयाः, अर्थात पाणिनेः छात्राः इत्यर्थः, पाणिनिशिष्याः इत्यभिप्रायः, पाणिनेः छात्राः। अस्य भावः एवं वर्तते, निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति इत्यर्थः। निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यम्, अर्थात अत्र तर्क्यते, अर्थात ऊह्यते इति ऊहः, विशिष्टः ऊहः व्यूहः, अर्थात विनाशोन्मुखनिमित्तकं कार्यम् इत्यर्थः। अकृतः नाम न क्रियते इत्यर्थः। तस्य उदाहरणं यदि दास्यामि तर्हि स्फुटी भविष्यति। पश्यन्तु, इदानीं किं कुर्मः, उदाहरणं दास्यामि प्रथमतः। अद्य मम कञ्चित् ग्रामं प्रति गन्तव्यं विद्यते, कञ्चित् ग्रामं प्रति गन्तव्यं, तत्र ग्रामे स्थातुं मम अवकाशः विद्यते, मम मित्रस्य गृहं, तत्र किञ्चित् मित्रं वर्तते, तन्मित्रस्य गृहं प्रति गत्वा तत्र अहं तत्रैव तिष्ठामि, तत्र मम वासः भवति। अतः अहं गच्छामि इति मम मनसि वर्तते, परन्तु यदि सः अर्थात तन्मित्रं तत्र न तिष्ठति, किन्तु सः बहिरेव गच्छति, तदा अहं चिन्तयामि, भोः यदि अहं गच्छामि तत्र मित्रस्य मेलनमेव न भवति चेत् तत्र स्थातुं मम संकोचः भवति, अतः अहं न गच्छामि इति चिन्तनं कृत्वा अहं मम गृहे एव वासं करोमि। एवञ्च इदं कार्यं वर्तते खलु, इदमेव कार्यं निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति, अर्थात निमित्तं मम गमने निमित्तं वर्तते मम मित्रस्य मेलनं, सः तन्मित्रम् एव तत्र न तिष्ठति चेत् तर्हि गत्वापि प्रयोजनं नास्ति। निमित्तं विनाशोन्मुखं दृष्ट्वा, अर्थात प्रथमतः एव चिन्तनं कृत्वा अहं तत्र न गच्छामि इत्यभिप्रायः। एवं लौकिक उदाहरणं दत्तवान् अहं, लोकन्यायसिद्धः इति। अत्र शास्त्रे तावत् भवति तस्य उदाहरणं सेदुषः इति। तत्र सेदिवस् इति शब्दः, सेदिवस् इति शब्दः, सेदिवस् इति शब्दस्य एवं भवति, सेदिवस् इत्यस्य सेदिवान्, सेदिवांसौ, सेदिवांसः इत्यादि रूपाणि भवन्ति। तत्र द्वितीया विभक्तौ बहुवचने तावत् सेदुषः इति रूपं भवति, सेदुषः इति। सेदुषः इत्यत्र यद्यपि सिदु धातुः वर्तते, सिदु धातुः तस्य वस् प्रत्ययः भवति, तदा किं भवति, सेदि इति भवति। सेदि इत्यत्र तावत् किं भवति चेत् सिदु इत्यत्र गुणः पुगन्तलघुपदस्य च इति गुणः आगत्य सेद् इति भवति। सेद् वस् इत्यवस्थायां तत्र आर्धधातुकस्य इड्वलादेः इति सूत्रेण इट् भवति चेत् सेदि वस् इति रूपं भवति। परन्तु सेदुषः इत्यत्र द्वितीया विभक्तौ
द्वितीया विभक्तौ किं भवति तत्र सेद् वस् इत्यवस्थायां वकारः इडागमनस्य अर्थात इट् आगमस्य निमित्तं वर्तते। वलादि आर्धधातुके परे खलु इट् विधानं भवति, इटः विधानं वलादि आर्धधातुके परे, परन्तु वस् इत्यत्र वकारः वलादिः वर्तते, परन्तु किं भवति तत्र वकारस्य सम्प्रसारणम् आगत्य उकारः भवति। तथा च उकारः भवति चेत् तर्हि किं भवति, इडागमस्य निमित्तं वर्तते वकारः, तस्य वकारस्यैव तत्र गमनं भवति चेत् तत्र न स्थास्यति, किन्तु तस्य उकारः आगच्छति। तथा च निमित्तं किम् इडागमस्य वकारः, सः यदि गच्छति तर्हि किं भवति, एतदपि इट् आगमः अपि गच्छति, इडागमः अपि गच्छति। कुतः इत्युक्ते निमित्तकस्य अपाये नैमित्तिकस्याप्यपायः इत्यस्ति नियमः। निमित्तकस्य अपाये अर्थात् इडागमस्य निमित्तं किं वर्तते वकारः, सः यदि गच्छति तर्हि नैमित्तिकस्यापि इडागमस्यापि तत्र स्थानं नास्ति, अतः सोऽपि गच्छति इति कृत्वा तादृशकार्यं न कुर्वन्ति। अर्थात् इडागमस्य कार्ये कृते अपि सः गच्छति चेत् प्रयोजनं नास्ति इति कृत्वा तद्वदेव खलु लोके सिद्धः वर्तते, प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरम् इति न्यायः वर्तते। प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरं, पङ्कः पङ्कः जानन्ति खलु कन्नडभाषायां, तत्र पङ्कः वर्तते। पङ्के यदि पादस्य प्रक्षेपं कुर्मः तर्हि किं कर्तव्यं, जलैः तस्य मार्जनं कर्तव्यम्। अतः पङ्के पादस्य प्रक्षालनात् एवमेव तत्र प्रक्षालनम् अकृत्वा एव गच्छामः चेत् तत्र प्रक्षालनमपि नास्ति, अतः तस्य मार्जनमपि न कर्तव्यम्। एवञ्च प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं, दूरे यदि तिष्ठामः वरं तदेव साधु इति। एवञ्च अत्रापि किं भवति, इडागमस्य कार्ये अपि इडागमे कृते अपि तस्य लोपः भवति निमित्तकस्य अपायात् इति कृत्वा तादृशं कार्यं न कुर्वन्ति। अतः सेद् वस् इत्यत्र द्वितीया विभक्तौ बहुवचने सेदुषः इति भवति, न तु सेदि उषः सेद्युषः इत्यादि रूपाणि। एवञ्च तत्र इडागमः न भवति इत्यभिप्रायः इति एवम् अस्य अभिप्रायः वर्तते। परन्तु एताः परिभाषाः उत्तरत्र परिभाषेन्दुशेखरः इति कश्चन ग्रन्थः वर्तते। तत्र बहुपरिभाषाः वर्तन्ते तत्र, परन्तु उदाहरणार्थम् अत्र काश्चन परिभाषाः उक्तवन्तः। तत्र तु बहुपरिभाषाः वर्तन्ते, तत् ग्रन्थः अन्यः तावदेव भवतां ज्ञानार्थम् उक्तवान् अहम्। इति परिभाषाप्रकरणम् इति परिभाषाप्रकरणम्। अद्य परिभाषाप्रकरणं समाप्तं। श्वः आरभ्य अत्सन्धिप्रकरणम् आरभ्यते। अत्सन्धिप्रकरणं भवतां तत्र यद्यपि अवकाशः एव नासीत्, प्रथमम् आर्यन् महोदयः ग्रामं प्रति गतवान्, अनन्तरं मानसः गतवान्, बहु समयः व्यतीतः। नो चेत् इदानीम् अत्सन्धिप्रकरणमपि सम्पूर्णं स्यात्। शीघ्रं पठित्वा आगच्छन्तु, चिन्तनं वदन्तु, शीघ्रं गच्छामः अग्रे। भवतु। व्यासाय भवनाशाय श्रीशाय विद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजा वन्दे परिव्राजक्रमत्तेन